श्री आदित्य स्तोत्रम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः। भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमशङ्काशो भास्वानदिति नन्दनः। ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवस्य देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। लोकशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सन संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां। पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः। भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमशङ्काशो भास्वानदिति नन्दनः। ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवस्य देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः।
चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः
दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः
कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्रष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्रष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो गृहपतिः सर्वलोकनमस्कृतः
जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति
चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः
चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इंद्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इंदुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नमामि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगो रविः भगत्तष्ट्वार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रियो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्तेऽप्सिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इंद्रो नलो यमश्चैव नैर्यतो वरुणो नीलः श्रीद ईशान इंदुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतन्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् इति श्री भविष्यपुराणे श्री आदित्यस्तोत्रम् सम्पूर्णम्।